इदानीं पिपासिता काकस्य कथां वदामः। एकः काकः अस्ति, सः बहु तृषितः। अत्र पश्यति जलं नास्ति, अत्र पश्यति जलं नास्ति, सर्वत्र पश्यति जलं नास्ति। आलोचयति नगरे गच्छति, नगरे गृहस्य उपरि एकं घटं पश्यति, घटे किञ्चित् जलमस्ति। अत्र पश्यति तत्र पश्यति सर्वत्र पश्यति, दूरे शिलाखण्डनं पश्यति, चञ्चुना स्वीकरोति घटे स्थापयति, चञ्चुना स्वीकरोति घटे स्थापयति, चञ्चुना स्वीकरोति घटे स्थापयति, तदा जलम् उपरि आगच्छति। काकस्य संतोष भवति, जलं पिबति, गृहं गच्छति। धन्यवादः।